यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अधर्मस्य तदात्मानम् सृजाम्यहम् परित्राणाय साधूना विना य च दुष्कृता धर्म संस्थापनाथाय सम्भवामि युगे युगे जय श्रीकृष्ण वसुदे वसुतन् देवङ्कंशचाडूरमर्दनम् देवकी परमानन्दं कृष्णो वन्दे जगद्गुरुं श्रीकृष्णो वन्दे जगद्गुरुं ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ षोडशोऽध्यायः श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानन्दमश्च यज्ञश्च स्वाध्यायस्तपार्जवम् अहिंसा सत्यमक्रोधस्त्यागशान्तिरपैशुनं दया भूतेष्वलोलुप्तं मार्दवं ह्रीरचापलम् तेजक्षमाधृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमीव च अज्ञानं चाभिजातस्य पाठ सम्पदमासुरीम् दैवीसम्पत्विमोक्षाय निबन्धाय सुरीमता मा शुतः सम्पदं दैवीमभिजातोऽसि पाण्डव द्वौ भूतसर्गौ दैव आसुरैव च दैवो विस्तरशः प्रोक्त आसुरं पार्थमिशृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचन्नापि चारो न तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत्कामहेतुकम् एतान्दिष्टिमवष्टव्यनष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणाक्षयाय जगतो हिताः काममाश्रित्य दुष्पूरन्दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्रहान् प्रवर्तन्ते शुचिव्रताः कामोपभोग पीयाच प्रलयाप्रिता कामोपरमाताविता आशापाश सैता काम क्रोधपरायणा ईहंती काम भोगाथम अन्यायीनाधसंचया इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुर्हनिष्ये च परानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्यो हि जनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्षि दास्यानि मोदिष्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु चौ आत्मसम्भावितास्तब्धा धनमानमदान्विताः यजन्ति नाम यज्ञैस्तिदम्भेना विधिपूर्वकम् अहङ्कारं बलन्दरपङ्कामं क्रोधं च संसृताः तान् हन्तु श्रुतः क्रूरान् संसारेषु न राधमान् आसुरी योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो त्रिभिधं नरकस्यीदन्द्वारन्नाशनमात्मनः कामः क्रूधस्तथा लोभस्तस्मादितत्रयन्त्यजेत् एतैर्विमुक्तः कौन्त्यतमुद्वारैस्त्रिभिरिनरः आचरत्यात्मनः श्रेयस्ततो याति पराङ्गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न सिद्धिमवाप्नोति न सुखं न पराङ्गतिं तस्माच्छास्त्रं प्रमाणन्ति कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु योगीशं सच्चिदानन्दं वासुदेवं व्रसप्रजप्रियं धर्मसंस्थापकौ वीरं कृष्णौ वन्दे जगद्गुरुं श्रीकृष्णौ वन्दे जगद्गुरुम् श्रीगुरुचरण सरोजर धारी रघुबर विमल जसुदायलचारी बुद्धिहीन तनु जानिके सुमिरौ पवन कुमार बलबुधि विद्या देहु मोहि हर कले सविकार जय हनुमान ज्ञान रामदूत अतुलित बलधामा अजनि पुत्र पवन सुतनामा महावीर विक्रम बजरङ्गी निवार सुमति के संगी, कञ्चन बरन विराज सुबेसा कानन कुण्डल कुञ्चित केसा हाथ वज्र औ ध्वजा विराजे का जने हू साजे शंकर सुवन केसरी नंदन तेज प्रताप महा जगवंदन विद्यावान कुनीयति चातुर राम काज करिवे को आतुर प्रभु चरित्र सुनिवे मन बसिया सूक्ष्म रूप धरि सिंहहि दिखावा रूप धरि जरा म रूप धरी असुर संहारे राम चंद्र के काज सवारे लाय सजीवन लखन जियाए श्री रघुबीर हर शि लाए रघुपति की भाई सहस बदन तुम रोजस गावे अस कही श्रीपति कंठ लगावे सनकादिक ब्रह्मादि मुनि सा नारद सारद सहित अहिसा जम कुबेर दिख जा कवि को कै थे तुम उपकार सुग्री बहिकीना राम मिलाय राज पद दीना तुमरो मंत्र विभीषण माना लंकेश्वर है सब जग जाना जुग सहस्र जो जन भानु लीलोता दुर फल जानू प्रभु मुद्रिका मेली माही जल दिला गए अचरज नाही दुर्गम काज जगत के जेते सुगम अनुग्रह तुम्हारे ते, ते राम दुआरे तुम रखारे बोतना आज्ञा बिनु पैसारे सब सुख है तुम्हारी सरना तुम रक्षक काहू को डरना आपन तेज संभारो आप ीनो लोक हाकते कापे भूत पिशाच निकट नहीं कट नी जब नाम जाम नासे रोग हरे सब पीरा जपत निरंतर हनुमत हनुमत वीरा ते हनुमान छुडावे मन क्रम वचन ध्यान लावे सब पर राम तपस्वी राजा दिन के काज सकल तुम साजा और मनोरथ जो कोई लावे सोई अमित जीवन फल पावे चारों पर ताप तुम्हारा है पर सिद्ध जगत उजियारा साधु संत के तुम रखवारे असुर निकंदन राम दुलारे अष्ट सिद्धि नौ निधि के दाता असवर दीन जानकी माता राम रसायन तुम्हारे पासा सदा रहो रघुपति के दासा तुम्हारे भजन राम को पावे जन्म जनम के दुख बिसरावे अंतकाल रघु पर पुर जाई जहाँ जन्म हरि भक्त कहाई और देवता चित्तन धरई हनुमत से सर्व सुख करई संकट कटे मिटे सब पीरा जो सुमिरै हनुमत बलबीरा जय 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 हनुमान गोसाईं कृपा करहु गुरुदेव की नाई जो सत बार पाठ कर कोई छूट ही बन्दि महा सुख होई जो यह पढ़े हनुमान चलीसा, होय सिद्धि साखी गौरीसा तुलसीदास सदा चेरा की जय नाथ हृदय महडेरा पवन तनय मङ्गलमूरतिरूप राम लखन सीता सहित हृदय बसहु सुर भूप सियावर रामचन्द्र की जय पवन सुत हनुमान की जय उमापति महा